प्रिय भक्तों, आज शनिवार का पावन दिन है, तो आज हम आपको भगवान शनिदेव का एक ऐसा चमत्कारी मंत्र सुनाने जा रहे हैं जिसका नियमित रूप से 108 बार जाप या श्रवण करने से भगवान शनिदेव की अपार कृपा आप पर और आपके परिवार पर बनी रहेगी। भगवान शनिदेव जो न्याय के देवता और कर्मफल दाता है, वे जीवन के समस्त कष्टों का नाश करते हैं और सौभाग्य प्रदान करते हैं। शनिदेव अच्छे कर्म करने वाले को अच्छा फल देते हैं और बुरे कर्म करने वाले को दंड देते हैं। शनिदेव की पूजा अर्चना करने से व्यक्ति के जीवन में व्याप्त सभी दुख और संकट दूर होते हैं। साथ ही करियर और कारोबार में व्यक्ति को मन मुताबिक सफलता प्राप्त होती है और शनिदेव की कृपा से शनि की बाधा और दोषों से मुक्ति मिलती है। और शनिवार के दिन उनकी पूजा और मंत्रों के जाप या सुनने मात्र से ही जीवन की सभी समस्याओं का समाधान होता है और घर परिवार में सुख शांति और समृद्धि बनी रहती है। तो आइए भक्तों, भगवान शनि देव के इस दिव्य मंत्र का जाप कर लेते हैं। तो उसके लिए बस आपको इस मंत्र को अपने घर या दुकान पर मोबाइल फोन पर चला देना है और ध्यान रहे इस मंत्र का कम से कम 108 बार जाप करें। और अगर किसी कारण से आप इस मंत्र का जाप करने में असमर्थ है तो आप इस मंत्र को अपने मोबाइल फोन पर लगाकर 108 बार अवश्य सुन ले। और वीडियो पसंद आए तो वीडियो को भी लाइक कर दे और हमारे चैनल को सब्सक्राइब भी जरूर से कर लें। और कमेंट में जय शनि देव की लिखना ना भूलें। और मंत्र इस प्रकार है। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं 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 तं नमामि शनैश्चरम्।